गतपाठे प्रकृतिभावस्य अध्ययनम् आरब्धम्। अष्टाध्याय्यां षष्ठे अध्याये प्रथमे पादे प्रकृतिभावप्रकरणं वर्तते। प्रकृत्या इति अधिकारः अस्ति। तत्र कानिचन सूत्राणि वर्तन्ते। सर्वाणि सूत्राणि कौमुद्याम् अस्मिन् प्रकरणे न सन्ति। तत्र सर्वत्र भाषापोः अपंस्फोटायनस्य इन्द्रे च एतानि त्रीणि सूत्राणि पूर्वस्मिन् प्रकरणे आसन्। ततः ऋतप्रगृह्य अचिनित्यम् इको सवर्णे शाकल्यस्य ह्रस्वश्च ऋत्यकः त्रीणि सूत्राणि प्रकृतिभावप्रकरणे एव वर्तन्ते। तानि सूत्राणि गतपाठे अस्माभिः दृष्टानि। ततः अप्लुतवदुपस्थिते ई चाक्रवर्मणस्य इति सूत्रद्वयम् अस्ति। तयोः निरूपणं कर्तव्यं। किन्तु ततः प्राक् अत्र अप्लुतवदुपस्थिते इत्यस्मिन् सूत्रे प्लुतपदं वर्तते। एवं प्लुतप्रगृह्य अचिनित्यम् इत्यत्रापि प्लुतः इति पदमासीत्। अतः प्लुतः कदा भवति इति वक्तव्यमस्ति। अप्लुतवदुपस्थिते इत्यस्य निरूपणार्थमपि प्लुतः कदा भवति इत्यस्य निरूपणम् अपेक्षितम्। एवञ्च अप्लुतवदुपस्थिते इति सूत्रस्य निरूपणात् प्राक् कदा प्लुतः भवति इति तत्सम्बद्धानि सूत्राणि इतः परं निरूप्यन्ते। प्लुतसंज्ञाविधायकं सूत्रम् अस्माभिः संज्ञाप्रकरणे दृष्टम्। इतः परं यानि सूत्राणि सन्ति तानि सूत्राणि कदा प्लुतः भवति वाक्यस्य टेः कदा प्लुतः भवति इति निरूपयन्ति। प्लुतविधायकानि सूत्राणि सर्वाणि अष्टमे अध्याये वर्तन्ते। तत्र अष्टमे अध्याये वाक्यस्य टेः प्लुतः उदात्तः इति अधिकारसूत्रम् तत्र अस्ति। वाक्यस्य टेः प्लुतः उदात्तः इदम् अधिकारसूत्रमस्ति। इतः आरभ्य अस्य अधिकारः एतावत्पर्यन्तं 108 इति लिखितमस्ति। अष्टोत्तरैकशतं तावत्पर्यन्तम् अस्य अधिकारः वर्तते। एवञ्च बहूनि सूत्राणि अस्मिन् प्रकरणे वर्तन्ते। किन्तु अत्रापि सर्वाणि सूत्राणि सिद्धान्तकौमुद्याम् अस्मिन् प्रकरणे न सन्ति। कानिचन प्रसिद्धान्येव सूत्राणि अत्र निरूपितानि, अन्यानि सूत्राणि अन्यस्मिन् प्रकरणे निरूपितानि। आरम्भतः प्रत्यभिवादे शूद्रे दूराद्धूते च हैहे प्रयोगे हैहयोः गुरोरहतोऽनन्त्यस्याप्येकैकस्य प्राचाम्। एतानि चत्वारि सूत्राणि एतान्येव अस्मिन् प्रकरणे सन्ति। चत्वारि एव प्लुतविधायकानि सूत्राणि। इतोपि बहूनि सूत्राणि वर्तन्ते। कानिचन सूत्राणि वेदे कदा प्लुतः भवति इति निरूपयन्ति। अतः कानिचन लोकेपि लोकसम्बद्धान्यपि वर्तन्ते, किन्तु तेषां निरूपणम् अस्मिन् प्रकरणे न कृतम्। अतः चतुर्णामेव सूत्राणां प्लुतविधायकानां निरूपणम् अस्मिन् प्रकृतिभावप्रकरणे वर्तते। तानि सूत्राणि इदानीम् अवलोकयामः। प्लुतप्रगृह्य अचिनित्यम् इको सवर्णे शाकल्यस्य ह्रस्वश्च ऋत्यकः अग्रिमं वाक्यस्य टेः प्लुतः उदात्तः। अष्टमे अध्याये द्वितीये पादे एवम् अधिकारः। तत्र प्लुतः कस्य भवति इति प्रश्ने वाक्यस्य टेः। कीदृशं वाक्यम् इति तु अग्रिमेषु सूत्रेषु ज्ञायते।
इदं तु अधिकारसूत्रम्, अतः अनुवर्तते अग्रिमेषु सूत्रेषु। तत्र सूत्रार्थः स्पष्टः भवति। प्रथमं सूत्रमस्ति अस्मिन् अधिकारे प्रत्यभिवादे अशूद्रे इति। अत्र प्रत्यभिवादः इति पदं वर्तते। कश्चन अभिवादनं करोति, यदा नमस्कारः क्रियते, अभिवादनं कुर्वन्ति, तदा तत्र कश्चन ज्येष्ठः अथवा गुरुः आशीर्वचनं करोति। आयुष्मान् भव इत्यादि किमपि तत्र वाक्यम् उच्यते। सः तादृशं वाक्यं प्रत्यभिवादः इति कथ्यते। अर्थात् अभिवादने कृते यद् आशीर्वचनं क्रियते तद्वाक्यं प्रत्यभिवादः इति व्यवह्रियते। एवञ्च प्रत्यभिवादे नाम तादृशवाक्यविषये प्लुतः विधीयते। कुत्र प्लुतः भवति इति चेत् वृत्तिं पठामः। अशूद्रविषये प्रत्यभिवादे यद्वाक्यं तस्य टेः प्लुतः स्यात्। प्रत्यभिवादे यद्वाक्यम्, अभिवादनम् आशीर्वचनं प्रत्यभिवादः। प्रत्यभिवादे किमपि वाक्यं भवति, आयुष्मान् भव इत्यादि किमपि वाक्यं भवति। प्रत्यभिवादे यद्वाक्यं तस्य टेः, वाक्यस्य टेः प्लुतः भवति। वाक्यस्य टेः प्लुतः इति तु अधिकारसूत्रात् अनुवर्तते। एवञ्च वाक्यस्य टेः प्लुतः भवति। कीदृशं वाक्यं? प्रत्यभिवादे यद्वाक्यम् इति तु अस्मात् सूत्रात् प्राप्तम्। प्रत्यभिवादे यद्वाक्यं तस्य टेः प्लुतः भवति। अत्र अशूद्रे इति पदं वर्तते। अशूद्रविषये इत्युक्तम्। एवञ्च शूद्रविषये प्रत्यभिवादः चेत् प्लुतः न भवति इत्यर्थः। उदाहरणं स च उदात्तः इत्यपि अधिकारसूत्रात् प्राप्तं। सः उदात्तस्वरं प्राप्नोति इति। तत्र उदाहरणम् अभिवादये देवदत्तोऽहम् इति कश्चन नमस्कारं अभिवादनं करोति। तदा प्रत्यभिवादवाक्यं भवति आयुष्मान् भव देवदत्त पृतः। प्रत्यभिवादे यद्वाक्यं, प्रत्यभिवादे वाक्यं किम्? आयुष्मान् भव देवदत्त इति प्रत्यभिवादवाक्यं। वाक्यस्य टेः, वाक्यस्य टिः कः? अयम् अन्तिमः अकारः, तस्य टिसंज्ञा। प्रत्यभिवादे यद्वाक्यं तस्य टिः अकारः, तस्य अकारस्य प्लुतः भवति। अतः आयुष्मान् भव देवदत्त इति वक्तव्यम्। अस्तु। एवञ्च अशूद्रविषये प्रत्यभिवादे यद्वाक्यं तस्य टेः प्लुतः भवति। तथा उदात्तः। स्त्रियां न इति वार्तिकं वर्तते। स्त्रियामपि प्लुतः न भवति। एवञ्च अर्थात् स्त्रियः प्रत्यभिवादे यद्वाक्यं तत्रापि प्लुतः नास्ति। उदाहरणार्थम् अभिवादये गार्गी अहम् इति तत्र अभिवादनं करोति। प्रत्यभिवादवाक्यं भवति आयुष्मती भव गार्गी। अत्र प्लुतः नास्ति। पुनश्च इतोपि अत्र विशेषः उच्यते। नाम गोत्रं वा यत्र प्रत्यभिवादवाक्यान्ते प्रयुज्यते तत्रैव प्लुतः इष्यते। प्रत्यभिवादवाक्ये सर्वत्र प्लुतः न भवति। यदि वाक्यस्य अन्ते नाम वर्तते, पूर्वस्मिन् उदाहरणे आयुष्मान् भव देवदत्त इति आसीत्। देवदत्त इति कस्यचित् नाम।
एवं प्रत्यभिवादवाक्यस्य अन्ते यदि नाम वर्तते अथवा गोत्रम् आयुष्मती भव गार्गी इत्यत्र इदं गोत्रवाचकं पदं गर्गः इति कश्चन तस्य अपत्यं भवति एषा अतः इदं गोत्रवाचकं पदं भवति अतः आयुष्मती भव गार्गी इत्यत्रापि प्लुतः प्राप्तः तत् न भवति इति अनेन तेन पूर्वेण वार्तिकेन उक्तम् एवञ्च प्लुतः कुत्र प्राप्यते इति चेत् नाम गोत्रं वा यत्र प्रत्यभिवादवाक्यान्ते प्रयुज्यते तत्र एव अनेन सूत्रेण प्लुतः एवञ्च यदि नाम नास्ति अथवा गोत्रवाचकं पदं किमपि नास्ति तर्हि प्लुतः न भवति उदाहरणार्थम् आयुष्मान् एधि एधि इति असुधातोः रूपम् अस्ति लोट्लकारे एधि इति रूपं भवति अत्र इदं तु क्रियापदमस्ति नाम अपि न प्रयुक्तं वाक्यस्य अन्ते गोत्रमपि न प्रयुक्तम् अतः प्लुतः न भवति एवं केवलम् आयुष्मान् भव इति उच्यते चेत् तदापि प्लुतः न भवति किमर्थं तत्रापि वाक्यस्य अन्ते नाम अपि नास्ति गोत्रमपि नास्ति एवं नाम गोत्रं वा यत्र प्रत्यभिवाक्यान्ते प्रयुज्यते तत्रैव अनेन सूत्रेण प्लुतः भवति शूद्रविषयेऽपि उदात्तः भवति वा इति प्रश्नः कृतः न भवति किमर्थं तत् अधिकारसूत्रं वर्तते टेः प्लुतः स च प्लुतः उदात्तः इति प्लुतः भवति चेदेव उदात्तः सः प्लुतः उदात्तः भवति प्लुतः एव न भवति चेत् उदात्तस्वरः अपि नास्ति अतः उदात्तः प्लुतसहचरितः प्लुतेन सह उदात्तः विधीयते प्लुतः अस्ति चेत् उदात्तः भवति सः प्लुतः एव न भवति चेत् तत्र उदात्तस्वरः अपि नास्ति अस्तु अग्रिमं वार्तिकं भो राजन्य विशां वेति वाच्यं वा इति वाच्यं विकल्पेन प्लुतः विधीयते भो शब्दस्य भोः इति शब्दः वर्तते तस्य राजन्य विशां राजन्य वैश्य वाचक नाम्नोः राजन्यः क्षत्रियः इति वक्तुं शक्यते एवञ्च क्षत्रियवाचकनाम्नः वैश्यवाचकनाम्नः च प्लुतः विकल्पेन भवति इति वार्तिकस्य अर्थः उदाहरणार्थम् अत्र आयुष्मान् एधि भोः अत्र भोः शब्दः प्रयुक्तः अतः तस्य प्लुतः भवेत् प्लुतः अचः एव भवितुमर्हति इत्यतः अत्र भो ओकारात् परं तत्र संख्या लिखिता अस्ति ततः विसर्गः वर्तते यतः विसर्गस्य प्लुतः न भवति प्लुतः इति स्वराणां धर्मः अतः तत्र अचः एव प्लुतः भोः इति एवं राजन्य नाम्नः उदाहरणं दीयते आयुष्मान् एधि इन्द्रवर्मान् इन्द्रवर्मन् इति संबोधनम् इन्द्रवर्मा इति कश्चन तस्य प्रत्यभिवादकाले वाक्यस्य टेः विकल्पेन प्लुतः आयुष्मान् एधि इन्द्रवर्मन् इत्यपि वक्तुं शक्यते आयुष्मान् एधि इन्द्रवर्मान् इत्यपि प्रयोगः शक्यते ततः वैश्यवाचकनाम्नः उदाहरणम् आयुष्मान् एधि इन्द्रपालिता इति
कश्चन वैश्यः तत्र वाक्यस्य टेः विकल्पेन कृतः आयुष्मान् एति इन्द्रपालित अथवा आयुष्मान् एति इन्द्रपालित इत्येवं विकल्पेन अत्र कृतः। Sir, in felicitating women, Pluta is okay or not? Plutah न भवति, स्त्रियां न इत्युक्तम्। अतः आयुष्मती भवगार्गी इति उदाहरणं दत्तम्। एवञ्च तत्र प्लुतः न भवति। स्त्रियः प्रत्यभिवादे प्लुतः नास्ति। देवदत्त इत्यत्र कथं त इति टी प्राप्यते? देवदत्त इत्यत्र त इत्यस्य टी संज्ञा न, अकारस्य एव टी संज्ञा। अचां मध्ये यः अन्त्यः, यः अन्तिमः वर्णः तस्य एव टी संज्ञा भवति। एवञ्च देवदत्त इत्यत्र अन्तिमः अचकः अकारः, तस्य टी संज्ञा। यदि अन्तिम अचः परं कश्चन हल् वर्णः अस्ति तर्हि द्वयोः अपि समुदायस्य टी संज्ञा इति उक्तम्। अतः देवदत्त इत्यत्र अकारस्य एव टी संज्ञा। भोः इति नाम न गोत्रम् अपि न खलु? सत्यं, भोः इति नाम अपि नास्ति, गोत्रमपि नास्ति, तथापि अनेन विकल्पेन कृतः विधीयते। अप्राप्तं विकल्प्यते। आयुष्मान् इति इन्द्रवर्मन् इत्यत्र प्राप्तं विकल्प्यते। आयुष्मान् इति भोः इत्यत्र कृतः अप्राप्तः विकल्प्यते। अस्तु, एवञ्च द्वयोः प्राप्तविकल्पः, एकस्य अप्राप्तविकल्पः। How do you apply this to विश्वजित्? विश्वजित् कस्य टी संज्ञा भवितुमर्हति? एवञ्च अन्तिमः अचकः विश्वजित्, अन्तिमः अच इकारः, ततः तकारः वर्तते। एवञ्च समुदायस्य टी संज्ञा, इत् इति समुदायस्य, विश्वजित् इत् इति समुदायस्य टी संज्ञा। यदि अत्र प्लुतः भवति तर्हि इकारस्य प्लुतः भवेत्, विश्वजीत् इति वक्तव्यं स्यात्। अस्तु, एवञ्च द्वितीयं सूत्रं दूरात् धूते च। अनेन सूत्रेणापि कृतः एव विधीयते। दूरात् हूते च इति विभागः। हूतम् इत्यस्य आह्वानम् इत्यर्थः। सन्धिः क्रियते चेत् दूरात् धूते इति भवति। एवञ्च तत्र दूरात् संबोधने, तत्र सक्षरवृत्तिं पश्यामः। दूरात् संबोधने यद्वाक्यं तस्य टेः प्लुतः स्यात्। दूरात् संबोधने, एवञ्च कश्चन दूरे वर्तते, अन्यः कश्चन अथवा काचित् तम् आह्वयति, इदं दूरात् संबोधनम्। एवं दूरात् संबोधने यद्वाक्यं तस्य वाक्यस्य टेः प्लुतः भवति अनेन सूत्रेण। उदाहरणार्थं देवदत्तः इति कश्चन, सः दूरे किमपि कार्यं कुर्वन् अस्ति, तं माता अथवा पत्नी अथवा अन्यः कश्चन आह्वयति। तदा वाक्यं किं भवति? सक्तून् पिब देवदत्त इति वाक्यं। वाक्यस्य टिः देवदत्त इत्यत्र विद्यमानः अकारः, तस्य अकारस्य कृतः भवति। एवञ्च सक्तून् पिब देवदत्त इति वाक्यं। प्रायः लोकेपि दूरात् संबोधनं क्रियते, तदा कृतः व्यवह्रियते प्रादेशिकभाषासु अपि। एवञ्च दूरात् संबोधने यद्वाक्यं तस्य टेः कृतः भवति। सक्तून् पिब देवदत्त इति आह्वयति।
अस्तु ततः दूरस्थितः शूद्रः चेत् इति प्रश्नम् अत्र तत् विषये नास्ति पूर्वस्मिन् प्रत्यभिवादविषये एव शूद्रविषये प्रत्यभिवादे इति वर्तते अस्मिन् सूत्रे निषेधः कोऽपि नास्ति अतः सर्वत्र पृथः भवितुमर्हति What does te indicate? Te विषये उक्तमस्ति टी इति काचित् संज्ञा व्याकरणशास्त्रे टिसंज्ञा इति टिसंज्ञायाः विषये विवरणं कृतम् अचोन्त्यादिटि इति सूत्रम् अचोन्त्यादिटि इति सूत्रेण टिसंज्ञा भवति अतः यदि न स्मरन्ति पुनः एकवारं तत् सूत्रं पश्यन्तु अचां मध्ये यः अन्त्यः सः टिसंज्ञां प्राप्नोति यदि अन्त्यागचः परं कश्चन हल् वर्णः अस्ति तर्हि समुदायस्य टिसंज्ञा राजन् इत्यत्र अन् इति संज्ञा अन्तिमः चकारः तस्मात् नकारः समुदायस्य राम इति पदमस्ति चेत् तदा अचः अन्तिमः अचः अन्तिमस्य अचः अकारस्य संज्ञा अतः टी इति काचित् संज्ञा व्याकरणशास्त्रे अचोन्त्याद् टी इति सूत्रं तस्य पृथः टेः पृथः भवति इति अत्र पृथः विधीयते टेः एवञ्च अग्रिमं सूत्रं हैहे प्रयोगे हैहयोः है पुनः हे इति पदद्वयं वर्तते संबोधने अनयोः प्रयोगः अनयोः प्रयोगे है अथवा हे अनयोः प्रयोगे अनयोः एव पृथः एतयोः प्रयोगे दूराद्धूते इदं पूर्वस्मात् सूत्रात् सम्बध्यते दूरात् आह्वाने यद्वाक्यं तत्र हैहयोः एव पृथः स्यात् इति नियमः क्रियते अन्येषां पृथः न भवति है अथवा हे अनयोः प्रयोगः कृतः चेत् तदा अनयोः प्रयोगः चेत् तदा अनयोः एव पृथः उदाहरणार्थं वाक्यस्य अन्ते भवेदित्यपि नास्ति अनयोः एव पृथः वाक्यस्य आरम्भे अस्ति चेदपि पृथः भवति अतः एव अत्र उदाहरणं दत्तं है राम इति वाक्यस्य अन्ते रामशब्दः वर्तते किन्तु वाक्यस्य अन्ते विद्यमानस्य रामशब्दस्य अत्र पृथः न भवति किमर्थं हैहे प्रयोगे हैहयोः एव पृथः अतः अत्र है इति इत्ययं शब्दः वर्तते अतः तस्य एव पृथः भवति यद्यपि सः वाक्यस्य आरम्भे अस्ति तथापि तस्य एव पृथः है पुनः हे द्वयोः सम्बोधने एव द्वयोः अपि प्रयोगः तत्र सम्बोधनविभक्तिः यदा पाठ्यते हे राम इति पाठयन्ति रामः रामो रामाः हे रामो हे रामाः इति पाठयन्ति एवञ्च स एव अत्रापि राम हे इत्यत्रापि सम्बोधन विषयकः अयं शब्दः रामहे इत्यत्रापि पृथः अत्र तु अन्ते अस्ति एवञ्च अन्तेपि भवितुमर्हति आरम्भेपि भवितुमर्हति अनयोः एव पृथः भवति अस्तु एवञ्च हैहे प्रयोगे हैहयोः एतयोः प्रयोगे दूराद्धूते यद्वाक्यं तत्र हैहयोः एव पृथः भवति एवं अन्तिमं सूत्रं पृथक्प्रकरणस्य इदम् अन्तिमं सूत्रं वस्तुतः अष्टाध्याय्यां बहूनि सूत्राणि वर्तन्ते किन्तु कौमुद्याम् अस्मिन् प्रकरणे कानिचन एव सूत्राणि चत्वारि एव सूत्राणि उक्तानि चतुर्षु सूत्रेषु इदम् अन्तिमं सूत्रम् गुरोरनृतोऽनन्त्यस्याप्येकैकस्य प्राचाम् गुरोः अनृतः अनन्त्यस्य अपि एकैकस्य प्राचाम् इति विभागः किमुच्यते अनेन सूत्रेण साक्षात् वृत्तिमेव पठामि दूराद्धूते यद्वाक्यम् इदं
सम्बद्धं पूर्वस्मात् सूत्रात् दूरात् धूते इति तत्रापि आसीत् तत्रापि सम्बद्धते दूरात् धूते यद्वाक्यं दूरात् धूते अर्थात् दूरात् आह्वाने यद्वाक्यं तस्य हृत्पिण्डस्य इत्यस्ति तदनन्तरं वदामि अनन्त्यस्यापि गुरोः एवञ्च दूरात् सम्बोधने किमपि वाक्यं भवति वाक्यस्य अन्त्यस्य टेः कृतः इति पूर्वम् उक्तम् एवञ्च देवदत्त इत्यत्र देवदत्त इति अन्त्यस्य एव कृतः भवति तत्तु अस्माभिः दृष्टं किन्तु अत्र किमुच्यते अनन्त्यस्यापि कृतः विधीयते अन्त्यस्य एव न अनन्त्यस्य अन्ते अविद्यमानस्य अपि कृतः भवति कस्य कृतः भवति गुरोः यस्य गुरुसंज्ञा अस्ति गुरु इति काचित् संज्ञा अस्माभिः संज्ञाप्रकरणे दृष्टा ह्रस्वं लघु ततः परं संयोगे गुरु इति सूत्रम् आसीत् संयोगे परे पूर्वस्य गुरुसंज्ञा उदाहरणार्थं देवदत्त इति पदमस्ति चेत् अत्र संयोगः कुत्र अस्ति देवदत्त तकारद्वयमस्ति अतः संयोगसंज्ञा वर्तते संयोगसंज्ञा कदा भवति अच्वर्णः नास्ति चेत् द्वयोः हल्वर्णयोः मध्ये अच्वर्णः नास्ति चेत् तदा संयोगः इति संज्ञा संयोगे परे ह्रस्वस्य गुरुसंज्ञा भवति त अत्र संयोगः वर्तते संयोगे परे ह्रस्वः कः द इत्यत्र विद्यमानः अकारः अस्य अकारस्य गुरु इति संज्ञा एवं द्वितीयं सूत्रमासीत् दीर्घञ्च इति दीर्घस्यापि गुरुसंज्ञा अस्ति अतः देवदत्त इत्यत्र एकारः दीर्घः दे इत्यत्र अस्यापि गुरुसंज्ञा वर्तते अतः संयोगे परे ह्रस्वस्य गुरुसंज्ञा एवं दीर्घस्यापि गुरुसंज्ञा द्वयोः गुरुसंज्ञा विधीयते सूत्रद्वयमस्ति अत्र अत्र किमुच्यते अनन्त्यस्यापि गुरोः अन्ते अविद्यमानस्य गुरोः अर्थात् गुरुसंज्ञायुक्तस्य वर्णस्य वा विकल्पेन कृतः भवति अन्त्यस्य एव कृतः इति नास्ति अनन्त्यस्यापि कृतः भवितुमर्हति इति अनेन सूत्रेण प्राप्यते किन्तु अनन्त्यस्य सर्वस्य न भवति गुरोः एव कृतः गुरुसंज्ञायुक्तस्य एव कृतः उदाहरणार्थं देवदत्त इत्येव वाक्यं स्वीकृतं देवदत्त इति इदानीं वाक्यम् अत्र किमपि अपेक्षितं चेत् आगच्छ देवदत्त इति योजयितुं शक्यते किन्तु देवदत्त इत्यत्र देव अन्त्यस्य तु कृतः भवत्येव तत्तु पूर्वेण दूराद्धूते च इत्यनेन एव प्राप्तमस्ति सप्तमं देवदत्त इत्यत्र अनन्त्यस्यापि कृतः विधीयते गुरोः एवञ्च दे इत्यस्यापि कृतः भवितुमर्हति देवदत्त इति एकारस्य कृतः भवितुमर्हति एवं दकार दकारोत्तरवर्ती अकारः यः अस्ति तस्यापि कृतः भवितुमर्हति देवदत्त इति अन्त्यस्य तु अस्त्येव देवदत्त इति एवं दूराद्धूते यद्वाक्यं तस्य अनन्त्यस्यापि गुरोः विकल्पेन कृतः भवति एकथैव सर्वेषां कृतः न भवति कस्यापि एकस्य वर्णस्य कृतः भवितुमर्हति अत्र गुरोः इति उक्तम् अतः गुरुसंज्ञा नास्ति चेत् कृतः न भवति
वकारोत्तरवर्ती अकारः यः अस्ति देव वकारोत्तरवर्ती अकारः तस्य प्लुतः न भवति किमर्थं तस्य अकारस्य गुरुसंज्ञा नास्ति अस्तु इदानीम् अत्र ऋग्भिन्नस्य इत्येकं पदमासीत् वृत्तौ तत् त्यक्तमासीत् कः अर्थः ऋकारस्य प्लुतः न भवति अनृतः इत्युक्तम् अतः ऋकारस्य प्लुतः नास्ति उदाहरणम् अत्र वर्तते कृष्ण इति कृष्ण इति अकारस्य प्लुतः भवति अन्ते विद्यमानस्य किन्तु ऋकारस्य कृ ककारोत्तरवर्ती ऋकारः तस्य प्लुतः न भवति ऋद्भिन्नस्य अनन्त्यस्यापि गुरोः विकल्पेन प्लुतः अस्तु गुरोः किम् अत्रैव उदाहरणं दत्तं वकारात् परस्य अकारस्य मा भूत् उक्तं देवदत्त इति यः वकारः वकारोत्तरवर्ती अकारः तस्य गुरुसंज्ञा नास्ति अतः तस्य अकारस्य प्लुतः न भवति अनृतः किम् अनृतः इति पदं सूत्रे अस्ति गुरोः अनृतः तस्य एव विवरणं ऋद्भिन्नस्य इति किम् उदाहरणं कृष्ण अत्र ऋकारस्य प्लुतः न भवति गुरोः अनृतः अनन्त्यस्य अपि एकैकस्य इति उक्तम् एकैकस्य इति किमर्थम् इति चेत् अत्र वदन्ति एकैकग्रहणं पर्यायार्थं पर्यायेण प्लुतः भवति एकथैव सर्वेषां प्लुतः न देवदत्त इति सर्वत्र प्लुतः न भवति एकस्मिन्नेव वाक्ये पर्यायेण प्लुतः एकारस्य प्लुतः कृतः चेत् अन्येषां प्लुतः न भवति अन्त्यस्य प्लुतः चेत् अन्येषां प्लुतः न भवति अतः पर्यायेण प्लुतः भवेत् इति वक्तुम् एकैकग्रहणम् प्राचाम् इति उक्तत्वात् विकल्पः अतः वृत्तौ वा इति पदं प्रयुक्तम् अत्र कश्चन पुनः विशेषः प्राचाम् इति योगः विभज्यते इत्युक्तं योगः सूत्रं विभज्यते अर्थात् गुरोरनृतोऽनन्त्यस्याप्येकैकस्य इति एकं सूत्रं प्राचाम् इति योगः विभज्यते इत्यनेन प्राचाम् इति अन्यत् किञ्चित् सूत्रम् एवञ्च कः अर्थः भवति इति चेत् प्राचाम् इति सूत्रं यत् सूत्रमस्ति तस्य कः अर्थः इति चेत् प्राचां मते प्लुतः भवति अन्येषां मते प्लुतः न भवति कुत्र इति न उक्तं गुरोरनृतोऽनन्त्यस्याप्येकैकस्य इति एकं सूत्रं प्रथमसूत्रस्य पूर्वोक्तः अर्थः दूरात् दूतेद्वाक्यं तस्य ऋद्भिन्नस्य इति अर्थः उक्तः सः अर्थः प्राचाम् इति द्वितीयं सूत्रं तत्र कस्यापि अनुवृत्तिः नास्ति प्लुतः इति तु अनुवर्तते प्राचां मते प्लुतः भवति इति एतावानेव अर्थः अन्येषां मते प्लुतः न भवति एवञ्च किं प्रयोजनम् अनेन योगविभागेन इति चेत् सर्वोऽपि प्लुतः विकल्प्यते पृथक्प्रकरणे येन सूत्रेण प्लुतः विधीयते सः सर्वः अपि प्लुतः विकल्पेन भवति इति अर्थः लभ्यते अतः पूर्वं कानिचन सूत्राणि दृष्टानि यत्र प्लुतः नित्यः आसीत् दूरात् सूते च यत्र वा इति पदं नासीत् तेः प्लुतः भवति इत्येव उक्तं हैहे प्रयोगे हैहयोः तयोः एव प्लुतः भवति इत्युक्तम् अत्र विकल्पः नासीत् किन्तु प्राचामिति योगविभागेन सर्वोऽपि प्लुतः विकल्प्यते अतः है राम इत्यत्र प्लुतः न क्रियते चेदपि दोषो नास्ति विकल्पेन प्लुतः एवं राम हे इत्यत्र हे इत्यस्य
प्लुतः न क्रियते चेदपि दोषो नास्ति। किमर्थं? प्लुतः विकल्प्यते। सर्वोऽपि प्लुतः अस्मिन् प्रकरणे प्लुतप्रकरणे उक्तः सर्वोऽपि प्लुतः विकल्पेन भवति इति अनेन योगविभागेन सूत्रविभागेन लभ्यते। तदेव उक्तम् इह प्राचाम् इति योगः विभज्यते। योगः सूत्रं विभज्यते। तेन सर्वः प्लुतः विकल्प्यते। सर्वोऽपि प्लुतः, न केवलम् अनेन सूत्रेण विहितः प्लुतः, किन्तु सर्वोऽपि प्लुतः योगविभागेन विकल्प्यते इति सिद्धम्। अस्तु, एवञ्च प्लुतविधायकानि 4 सूत्राणि अस्मिन् प्रकरणे निरूपितानि। किमर्थं प्लुतस्य विषये उक्तं? प्रथमसूत्रम् अस्माभिः दृष्टं प्लुतप्रगृह्या अचिनित्यम्। प्लुताः प्रगृह्याश्च वक्ष्यन्ते ते अचिपरे प्रकृत्या स्युः इति पूर्वमुक्तम्। एवञ्च अचिपरे सन्धिकार्यं न भवति। प्लुतात् अचिपरे सन्धिकार्यं न भवति इति पूर्वम् उक्तम्। एवञ्च प्लुतः कुत्र भवति इति वक्तुम् एतानि सूत्राणि अत्र उल्लिखितानि। अस्तु, इदानीं पुनः अग्रिमं सूत्रं प्रकृतिभावप्रकरणे विद्यमानम् अप्लुतवदुपस्थिते। इदं सूत्रद्वयं त्यक्तमासीत् प्रकृतिभावप्रकरणे, मया आरम्भे दर्शितं। तत्र प्लुतविधायकानि सूत्राणि पश्यामश्चेदेव ज्ञायते। 8मे अध्याये 2 पादे सन्ति 4 सूत्राणि निरूपितानि। इदानीं पुनः 6 अध्याये 1 पादे विद्यमानानि सूत्राणि, अर्थात् प्लुतप्रकरणे विद्यमानानि सूत्राणि, सूत्रत्रयम् आदौ निरूपितम्, अवशिष्टं सूत्रद्वयम् इदानीं निरूप्यते। अप्लुतवत् उपस्थिते इति सूत्रम्। अत्र साक्षात् वृत्तिं पश्यामः। उपस्थित इति पदमस्ति। उपस्थितः, उपस्थितो नाम कः इति चेत् विवरणं कृतम्। अनार्षः इति शब्दः इति। अनार्षः इति शब्दः कः अर्थः? अनार्षः इति शब्दः इत्यस्य ऋषिः नाम वेदः, अनार्षः इति शब्दः नाम अवैदिकः इति शब्दः। वेदे प्रयुक्तः न। वेदे नाम मन्त्रभागे, संहितायां, ब्राह्मणे अथवा आरण्यके, एवं मन्त्रे एव अथवा ब्राह्मणे एव अप्रयुक्तः इति शब्दः अनार्षः इति शब्दः भवति। स एव उपस्थितः इति पदस्य अर्थः। अप्लुतवत् उपस्थिते, उपस्थिते परे। उपस्थिते परे इत्यस्य कः अर्थः? अनार्षे इति शब्दे परे, अर्थात् अवैदिके इति शब्दे परे। अवैदिके इत्यस्य वेदे पठितः न, मन्त्रे ब्राह्मणे कुत्रापि विद्यमानः, तादृशः इति शब्दः। लौकिकः इत्यर्थः। एवञ्च उपस्थितः अनार्षः इति शब्दः तस्मिन् परे, तादृशे इति शब्दे परे किं भवति? प्लुतः अप्लुतवत् भवति। प्लुतः अप्लुतः भवति इति न उच्यते। प्लुतः अप्लुतवत् भवति इति उच्यते। कः भेदः अत्र इति चेत् अग्रे इतोपि स्पष्टं भवति, किन्तु सामान्यतः किं ज्ञातव्यम् इति चेत् प्रकृतिभावः न भवति। प्लुतः अस्ति किन्तु प्रकृतिभावः न भवति। प्लुतः किमर्थं क्रियते? एकं प्रधानं प्रयोजनमस्ति, प्रकृतिभावः। एवञ्च प्लुतनिमित्तकं, प्लुतनिमित्तकः प्रकृतिभावः न भवति इत्यर्थः। एवञ्च अनार्षे इति शब्दे परे
प्लुतः अप्लुतवद् भवति अर्थात प्लुतनिमित्तकः प्रकृतिभावः न भवति। अत्र केषुचित् पुस्तकेषु दोषः वर्तते, अप्लुतकार्यं प्रकृतिभावं न करोति इत्यस्ति। प्लुतकार्यं प्रकृतिभावं न करोति इति समीचीनं वाक्यम्। अत्र अकारः योजितः वर्तते, प्रायः चौखम्बा पुस्तके तथा अस्ति इति भाति। अतः यदि दोषः अस्ति परिष्कुर्वन्तु। प्लुतकार्यं प्रकृतिभावं न करोति इति वाक्यम्। प्लुतकार्यं किं प्रकृतिभावः तत् न भवति इत्यर्थः। उदाहरणं दीयते, सुश्लोका इति। इदम् उदाहरणं सुश्लोकेति इति उदाहरणम्। इदम् उदाहरणं दर्शयितुं विभज्य दत्तम् अत्र सुश्लोका इति। अत्र सुश्लोका प्लुतः वर्तते। प्लुतः अस्ति चेत् किं भवति? अचिपरे प्रकृतिभावः भवेत्, किन्तु प्रकृतिभावः न भवति, प्लुतकार्यं न भवति, तदा सन्धिः भवति। अतः सुश्लोक इति अकारादिकारे परे गुणसन्धिः, सुश्लोकेति। अस्तु, एवञ्च वस्तुतः इदं सुश्लोक इति पदं वेदे अस्ति, तैत्तिरीय आरण्यके वर्तते। तत्र प्लुतः पठ्यते सुश्लोका इति संबोधनम्। अत्र पदपाठकाले इति शब्दं योजयन्ति। पदपाठः इति प्रायः पदं श्रुतं स्यात्। तत्र वेदाध्ययनकाले पदपाठः, क्रमपाठः एतादृशपदानि प्रयुज्यन्ते। मूलपाठः, पदपाठः नाम तत्र पदविभागः प्रदर्श्यते पदपाठे, कथम् अत्र पदस्य विभागः इति च। पदविभागकाले तत्र अन्यानि पदानि योजयन्ति। उदाहरणार्थं सुश्लोक इति पदं वेदे अस्ति, किन्तु पदपाठकाले इति पदं योजयन्ति। सुश्लोक इति पदं योजयन्ति। अयम् इति शब्दः वेदे विद्यमानः न, अतः अयम् अनार्षः इति शब्दः। अर्थात् पदपाठः यैः लिखितः तैः इति शब्दः अत्र योजितः, अतः अयम् अवैदिकः इति शब्दः। अवैदिके इति शब्दे परे प्लुतः अप्लुतवद् भवति। प्लुतः अस्ति चेदपि प्लुतनिमित्तकं कार्यं न भवति, अतः गुणसन्धिः सुश्लोकेति इति रूपं सिद्ध्यति। संहितायामपि अस्ति इति अत्र लिखितं। संहिता 1.8 इति किञ्चित् लिखितमस्ति। अस्तु, इदानीम् अप्लुतवत् भवति इति उक्तं। वत् इति योजितमस्ति अत्र। वत् किम् इति प्रश्नः कृतः। प्लुतः अप्लुतः भवति इत्येव वदन्तु। किमर्थं प्लुतः अप्लुतवत् भवति इति विशेषेण उच्यते इति प्रश्नः। अतः तस्य किञ्चित् उदाहरणं दीयते। अत्र विवरणं कुर्वन्ति। प्लुतः अप्लुतवत् भवति इति अनुक्त्वा प्लुतः अप्लुतः भवति इत्युक्ते कः अर्थः सूत्रस्य? अप्लुतः इत्युक्ते अप्लुतः एव विधीयेत च प्लुतस्य स्थाने अप्लुतस्य विधानम् इत्यर्थः भवति। प्लुतः अस्ति, तस्य स्थाने प्लुताभावः विधीयते इति अर्थः लभ्यते। तदा कः क्लेशः इति चेत् प्लुतश्च निषिध्येत। प्लुतः तत्र न भवत्येव,
किमर्थं प्लुतस्य अभावः खलु विधीयते अतः प्लुतस्य निषेधः इत्यर्थः अवैदिके इति शब्दे परे प्लुतः न भवति प्लुतस्य उच्चारणमपि न भवति इति अर्थः लभ्यते अस्तु तेन कः क्लेशः कथञ्चित् सन्धिः भवति खलु प्लुतः वर्तते चेदपि प्लुतस्य श्रवणं न भवति सन्धि प्रकृतिभावः नास्ति इति कारणेन सन्धिः क्रियते अतः कः भेदः जातः अप्लुतवत् इति कथनस्य अप्लुतः इति कथनस्य च कः भेदः इति चेत् क्वचित् क्लेशः अस्ति कुत्र अग्नि इति किञ्चित् उदाहरणम् अग्निः अग्नि द्विवचनम् इदं तु सम्बोधनद्विवचनं प्रथमाविभक्तिद्विवचनं न अतः एव अत्र प्लुतः लिखितः अस्ति अग्नि इति सम्बोधनम् इति पदं वर्तते इदानीम् अत्र अग्नि इति द्विवचनम् ईकारान्तं द्विवचनम् इति कारणात् अस्य प्रगृह्य संज्ञा अस्ति तत् सूत्रम् इतोपि न पाठितम् अग्रिमं सूत्रम् अत्रैव अस्ति ईदुदे द्विवचनं प्रगृह्यम् इति अस्मिन्नेव पृष्ठे पठामः किन्तु तत्र किम् उच्यते इति चेत् ईकारः ईकारान्तं द्विवचनं चेत् तस्य प्रगृह्य संज्ञा अस्ति अग्नि इति ईकारान्तं पदं द्विवचनम् अतः अस्य प्रगृह्य संज्ञा अस्ति प्रगृह्य संज्ञा अस्ति चेत् प्लुत प्रगृह्या अचि नित्यम् इत्यनेन प्रकृतिभावः भवति प्लुतस्य उदाहरणानि दृष्टानि प्रगृह्य संज्ञा अस्ति चेदपि प्रकृतिभावः प्लुत प्रगृह्याः अचि नित्यम् इदानीम् अस्मिन् उदाहरणे प्लुतः वर्तते अग्नि इति प्लुतः वर्तते किन्तु प्लुतं निमित्तीकृत्य प्रकृतिभावः नास्ति प्लुतः वर्तते प्लुतं निमित्तीकृत्य प्रकृतिभावः न किन्तु प्रगृह्य संज्ञामाश्रित्य प्रकृतिभावः अस्तु कश्चन भेदः अस्ति पूर्वं यानि उदाहरणानि दृष्टानि तत्र प्लुतः अस्ति एवञ्च प्लुतः वर्तते अचिपरे प्रकृतिभावः इत्युक्तम् अस्मिन् उदाहरणे प्लुतः अपि वर्तते ईकारस्य प्रगृह्य संज्ञापि अस्ति अत्र प्लुतमाश्रित्य प्रकृतिभावः न प्रगृह्य संज्ञामाश्रित्य प्रकृतिभावः कः भेदः भवति इदानीम् अत्र अप्लुतवत् अप्लुतः अप्लुतवत् इति पाणिनिना प्रयुक्तं कः भेदः अत्र इति चेत् यदि अप्लुतः इति उच्यते सूत्रे प्लुतः अप्लुतः भवति इति उच्यते चेत् प्लुतस्य अभावः विधीयते इत्यर्थः एवञ्च अग्नि इति इत्यत्र इति शब्दः अस्ति अवैदिकः अतः प्लुतः अप्लुतः भवति एवञ्च प्लुतः न भवति इत्यर्थः लभ्यते यदि अप्लुतवत् भवति इति उच्यते वत् इति योज्यते चेत् प्लुतं निमित्तीकृत्य प्रकृतिभावः न भवति अर्थात् प्लुतः अस्ति किन्तु प्लुतम् आश्रित्य प्रकृतिभावः न भवति इति एतावानेव अर्थः अतः अग्नि इति इत्यत्र प्लुतमाश्रित्य प्रकृतिभावः वक्तुं न शक्यते अत्र तु प्रगृह्य संज्ञामाश्रित्य प्रकृतिभावः एवञ्च प्लुतः श्रूयते प्लुतः न निर्गच्छति अतः अप्लुतवत् इति कथनेन अग्नि इति इत्यस्मिन् उदाहरणे प्लुतस्य श्रवणं भवति यदि प्लुतः अप्लुतः भवति इति उच्येत तर्हि
प्लुतस्य श्रवणमेव न स्यात्। अतः वत् इति योजितं। प्लुतः अप्लुतवद् भवति इति सूत्रकारेण उक्तम्। अस्तु, स्पष्टम् इति चिन्तयामि। अतः पुनः अत्र वाक्यं पठामः। किमस्ति? वत् किम्? वत् किम्? अप्लुतः इत्युक्ते अप्लुतः एव विधीयेत, अप्लुतस्य विधानं स्यात्। अर्थात् किं भवति? प्लुतश्च निषिध्येत, प्लुतस्य निषेधो भवति। तथा च प्रगृह्याश्रये प्रकृतिभावे, प्रगृह्य संज्ञामाश्रित्य यत्र प्रकृतिभावः, प्रकृतिभावे प्लुतस्य श्रवणं न स्यात्। अप्लुतस्य विधाने प्लुतस्य श्रवणं न स्यात्। अप्लुतवत् इत्युक्ते प्लुतस्य श्रवणं भवति इति प्रयोजनम्। अतः अग्नि इति अस्मिन् उदाहरणे प्लुतस्य श्रवणं भवेत्, अतः अप्लुतवत् इति उक्तम्। अस्तु, अग्रिमं सूत्रम् ई चाक्रवर्मणस्य। चाक्रवर्मणः इति कश्चन प्राचीनः वैयाकरणः, तस्य मते इत्यर्थः। किं भवति? ईकारः प्लुतः अचिपरे अप्लुतवत् वा विकल्पेन भवति। पूर्वेण सूत्रेण अप्लुतवद्भावः, नित्यम् अप्लुतवद्भावः विधीयते इति शब्दे परे, अनेन सूत्रेण तद् विकल्प्यते। अचिपरे विकल्पेन अप्लुतवद्भावः। ईकारः भवेत् तत्र, ईकारः प्लुतः अचिपरे अप्लुतवत्, अर्थात् प्रकृतिभावः न भवति। उदाहरणार्थं चिनुहि इति उदाहरणं स्वीकृतम्। अप्लुतवत् भवति चेत् सन्धिकार्यं भवति चिनुहीति इति रूपम्। विकल्पेन इत्यतः पक्षे चिनुहि इति इत्यपि रूपं सिद्ध्यति। एवं चिनुहि इदं प्लुतस्य श्रवणं भवति चेत्, प्रकृतिभावः नास्ति चेत् चिनुहीदं पक्षे प्रकृतिभावः, पक्षे सन्धिकार्यम्। अस्तु, अत्र एकं पदं प्रयुक्तम्, उभयत्र विभाषा इयम्। इयं विभाषा, अनेन सूत्रेण विधीयमाना विभाषा उभयत्र विभाषा। कः अर्थः उभयत्र विभाषा इत्यस्य इति चेत् पूर्वं मया उक्तं, तत्र वार्तिकस्य भोराजन्यविषाम् इत्यस्य निरूपणकाले उक्तं प्राप्तविभाषा अप्राप्तविभाषा इति। किमस्ति अत्र? ई चाक्रवर्मणस्य इत्यस्मिन् सूत्रे अचिपरे इत्यस्ति। ईकारः प्लुतः अचिपरे, अप्लुतवदुपस्थिते इत्यस्मिन् सूत्रे इति शब्दे परे इत्युक्तम्। इति शब्दे परे एव अप्लुतवद्भावः विहितः। अत्र तु अचिपरे अप्लुतवद्भावः विधीयते। एवञ्च इति शब्दे परे पूर्वेण सूत्रेण अप्लुतवद्भावः प्राप्तः, तत् विकल्प्यते। इति शब्दे परे अप्लुतवदुपस्थिते इति सूत्रेण अप्लुतवद्भावः प्राप्तः, तत् अनेन सूत्रेण विकल्प्यते। अन्यस्मिन् अचिपरे इति शब्दः न, अन्यः कोऽपि वर्तते। उदाहरणार्थम् इदम् इति दत्तम्। अत्र इति शब्दः नास्ति। अत्र तु पूर्वेण सूत्रेण अप्लुतवद्भावः न प्राप्तः।
इदम् इति लिखामि। अस्य इदं शब्दे परे अप्लुतवद्भावः पूर्वेण सूत्रेण न प्राप्तः। तत्रापि अनेन सूत्रेण विकल्पेन अप्लुतवद्भावः विधीयते। एवञ्च इति शब्दे परे अप्लुतवद्भावः प्राप्तः, प्राप्तस्य विभाषा, अतः प्राप्तविभाषा, प्राप्तविभाषा पूर्वेण सूत्रेण प्राप्तं विकल्प्यते, प्राप्तविभाषा। इदं सिनुहि इदम् इत्यत्र इदं शब्दे परे अप्लुतवद्भावः न प्राप्तः, अप्राप्तः अयम् अप्लुतवद्भावः, किन्तु विकल्पेन विधीयते अनेन सूत्रेण, अतः अप्राप्तविभाषा। प्राप्तस्यापि विकल्पः अप्राप्तस्यापि विकल्पः, अतः प्राप्तविभाषा अप्राप्तविभाषा। एवम् एकेन सूत्रेण कार्यद्वयं क्रियते चेत्, प्राप्तविभाषा अप्राप्तविभाषा क्रियते चेत् तदा उभयत्र विभाषा इति उच्यते। उभयत्र विभाषा। उभयत्र विभाषा इयम् इत्युक्तम् अत्र। एवञ्च कः अर्थः? अनेन सूत्रेण प्राप्तस्य अप्लुतवद्भावस्य विकल्पः क्रियते, इति शब्दे परे अप्लुतवद्भावः प्राप्तः तद् विकल्प्यते। इदम् इत्यस्मिन् परे अप्लुतवद्भावः न प्राप्तः, सोऽपि अनेन सूत्रेण विकल्प्यते, अतः उभयत्र विभाषा इयम्, इयं विभाषा उभयत्र विभाषा, प्राप्तविभाषा अप्राप्तविभाषा च इत्यर्थः। अस्तु, प्रश्नः अस्ति वा? प्रत्यभिवादे इत्यत्र स्वं रूपं शब्दस्य न प्रवर्तते वा? कथं तस्य सम्बन्धः? इदं चिनुहि इत्यस्य अर्थं वदतु आचार्य। चिनुहि इति चिनोति, ची चयने इति धातुः। चिनु इति इदं विभज्य धातुमस्ति। चिनु इति एकं पदं भिन्नं। चिनु हि इति पृथक् लेखनीयम्। चिनु हि इति अत्र पदत्रयमस्ति। एवञ्च हि इति किञ्चित् अव्ययम् अत्र। लोट्लकारे उक्तं चिनु इत्येव रूपम्। अयम् अजन्तः धातुः, हलन्तः चेदेव हि लोट्लकारे भवितुमर्हति, शक्नुहि इत्यादौ। अतः चिनु इत्येकं पदं, हि इति अव्ययम्। चिनु हि इति। अस्तु। एवञ्च हेः पृथः कृतः अत्र, चिनु हि इति। सम्यक्। अतः अयं वैदिकः प्रयोगः न, पदद्वयम् अस्ति अत्र, चिनु हि इति। अत्र उट्टङ्कनदोषः वर्तते पुस्तके, विभज्य लेखनीयम् आसीत्, सर्वं योजितमस्ति। इति शब्दस्य परे अप्लुतवत् उपस्थिते सूत्रेण अप्लुतवद्भावः प्राप्तः किल महोदय? सत्यम्। इति शब्दे परे पूर्वेण सूत्रेण अप्लुतवत् उपस्थिते इति सूत्रेण अप्लुतवद्भावः प्राप्तः, अत्र विकल्पः। इदं शब्दे परे तु अप्लुतवद्भावः न प्राप्तः, विकल्पः, अतः एव उभयत्र विभाषा इत्युक्तम्। अस्तु। एवञ्च एतावता किम् उक्तम् इति चेत्,
प्रकृतिभावसम्बद्धानि पञ्चसूत्राणि पुनः एकवारम् अष्टाध्यायीं यदि पश्यामः इतः आरभ्य पृथक्प्रगृह्या अचिनित्यम् इदं तु त्यक्तमस्ति छन्दसि इति वर्तते अतः इकोसवर्णे शाकल्यस्य ह्रस्वश्च ऋत्यकः अप्लुतवदुपस्थिते ई चाक्रवर्मणस्य पञ्चसूत्राणि प्रकृतिभावसम्बद्धानि अत्र उक्तानि अन्यानि अपि वर्तन्ते किन्तु अस्मिन् प्रकरणे न सन्ति तानि सूत्राणि पृथसम्बद्धानि अपि बहूनि सूत्राणि वर्तन्ते अष्टाध्याय्यां तत्र आरम्भतः चत्वारि सूत्राण्येव अस्मिन् प्रकरणे निरूपितानि वाक्यस्य टेः पृथः उदात्तः इत्यतः आरभ्य प्रत्यभिवादे शूद्रे दूरात् धूते च हैहे प्रयोगे हैहयोः गुरोरमृतोऽनन्त्यस्याप्येकैकस्य प्राच एतानि चत्वारि सूत्राण्येव अस्मिन् प्रकरणे निरूपितानि इतः परं प्रगृह्य संज्ञा कुत्र भवति इति निरूप्यते पृथविषये निरूपणं समाप्तं प्रकृतिभावस्य निरूपणमपि समाप्तम् इतः अवशिष्टं किमस्ति पृथ प्रगृह्याचिनित्यम् इत्यत्र प्रगृह्यपदमासीत् अतः प्रगृह्य संज्ञा कुत्र भवति इति वक्तव्यमस्ति तत्तु संज्ञाप्रकरणेन निरूपितम् अतः अस्मिन् प्रकरणे तानि सूत्राणि निरूपयन्ति प्रगृह्य संज्ञा सम्बद्धानि सूत्राणि सर्वाणि अपि प्रथमे अध्याये प्रथमे पादे वर्तन्ते संज्ञा सूत्राणि इति कारणात् तत्र तु सर्वाणि सूत्राणि निरूपितानि अत्र सिद्धान्तकौमुद्यां दर्शयामि कति सूत्राणि वर्तन्ते इति प्रथमाध्याये प्रथम पादे इतः आरभ्य ईदूदे द्विवचनं प्रगृह्यम् इत्येव प्रथमसूत्रम् अत्र प्रगृह्यम् इति पदमस्ति अनुवर्तते ततः अधसोमात् शे निपात एकाजनाम् ओत् सम्बुद्धौ शाकल्यस्येतावनार्षे ऊञः ऊं ईदूतौ च सप्तम्यर्थे एतावन्ति सूत्राणि वर्तन्ते ततः अग्रिमं सूत्रं तु गुसंज्ञाविधायकं सूत्रं गाथा पदा इति एतानि सर्वाणि सूत्राण्यपि अस्मिन् प्रकरणे एव सन्ति प्रकृतिभावप्रकरणे एव एतानि सर्वाणि सूत्राणि एवञ्च प्रगृह्य संज्ञाविधायकानि सर्वाणि सूत्राण्यपि अस्मिन्नेव प्रकरणे निरूपितानि अतः अग्रिमं सूत्रम् अत्र ईदूदे द्विवचनं प्रगृह्यम् इति अस्तु अग्रिमपाठे एतानि सर्वाणि सूत्राणि पश्यामः किमर्थम् अत्र सूत्रे दीर्घः इकारः अस्ति इदाहरणे नास्ति इति किमर्थम् उक्तं न ज्ञातम् अत्र प्रायः चिनु ई इति एवं लिखितमस्ति इति भाति सत्यम् ई इत्यत्र दीर्घः लिखितः ततः परं त्रयम् इति लिखितमस्ति उदाहरणे चिनुहि ह्रस्वं लिखित्वा एवं त्रयम् इति लिखितमस्ति एवं तु उट्टङ्कनदोषः अस्ति समानरीत्या लेखनीयमासीत् अत्र प्लुतः इति वक्तव्यमस्ति इकारः प्लुतः इति लेखनीयमासीत् तैः तदर्थं दीर्घं लिखित्वा त्रयम् इति लिखितवन्तः तथा च तत्रापि तथैव लेखनीयमासीत् यतः उभयत्रापि प्लुतः एव उच्यमानः अस्ति ई चाक्रवर्मणः इत्यत्रापि प्लुतः इकारः एव विवक्षितः उदाहरणेपि प्लुतः इकारः एव विवक्षितः किन्तु लेखने दोषः वर्तते एकत्र दीर्घः लिखितः एकत्र ह्रस्वः लिखितः अस्ति अस्तु एवञ्च उट्टङ्कनदोषाः सर्वेपि चिनुहि इत्यत्रापि विभज्य लेखनीयमस्ति तदपि योजयित्वा लिखितं केचन पुस्तके दोषाः वर्तन्ते अस्तु प्रश्नः समीचीनः सः दोषः तावदेव अस्तु तर्हि अत्र समापयामः श्वः अहं पाठयितुं न शक्नोमि अतः पुनः अग्रिमसप्ताहे एव इतः परं किञ्चित् अवशिष्टमस्ति प्रगृह्यसंज्ञाविषये तत् समाप्य अग्रिमं प्रकरणं हल्सन्धिप्रकरणम् अतः अग्रिमपाठे वयं समाप्य अग्रिमं प्रकरणं प्रविशामः अस्तु मङ्गलम् मुनित्रयं नमस्कृत्य यदुक्तैः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते।